ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। अथ ध्यानम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पट्टाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरो किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धनम् ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनं धान्यप्रदायिनीं डमरुवाद्यप्रियाद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। अथ महागौरी कवचम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभोग्रहो न पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट पातु स्वाहा मां सर्ववदनो। इति श्री महागौरी कवचम संपूर्णम्। श्री भगवती महागौर्यै नमः। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। या देवी सर्वभूतेषु मा महागौरीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। अथ ध्यानम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां
वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पट्टाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरो किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। अथ स्तोत्रम्। सर्वसङ्कटहन्त्री त्वं हि धनम् ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनं धान्यप्रदायिनी डमरुवाद्यप्रियाद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। अथ महागौरी कवचम्। ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभोग्रहो न पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट पातु स्वाहा मां सर्ववदनो। इति श्री महागौरी कवचम सम्पूर्णम्। श्री भगवती महागौर्यै नमः। ओम देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। अथ ध्यानम्। वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पट्टाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरो किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। अथ स्तोत्रम्। सर्वसङ्कटहन्त्री त्वं हि धनम् ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनं धान्यप्रदायिनी डमरुवाद्यप्रियाद्या
महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् अथ महागौरी कवचम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो ग्रहो न पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट पातु स्वाहा मां सर्ववदनो इति श्री महागौरी कवचम सम्पूर्णम्। श्री भगवती महागौर्यै नमः। ओम देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। या देवी सर्वभूतेषु मा महागौरी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। अथ ध्यानम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पट्टाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरो किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धनम् ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनं धान्यप्रदायिनीं डमरुवाद्यप्रियाद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् अथ महागौरी कवचम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो ग्रहो न पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट पातु स्वाहा मां सर्ववदनो इति श्री महागौरी कवचम सम्पूर्णम्। श्री भगवती महागौर्यै नमः। ओम देवी महागौर्यै नमः।
श्रीं क्लीं ह्रीं वरदायै नमः। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। अथ ध्यानम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजे। पट्टाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरो किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम्। अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धनम् ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम्। सुखशान्तिदात्री धनं धान्यप्रदायिनीं डमरुवाद्यप्रियाद्या महागौरी प्रणमाम्यहम्। त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम्। अथ महागौरी कवचम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो ग्रहो न पादयो। ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोतचिबुको फट् पातु स्वाहा मां सर्ववदनो। इति श्री महागौरी कवचम् सम्पूर्णम्। श्री भगवती महागौर्यै नमः। ॐ देवी महागौर्यै नमः। श्रीं क्लीं ह्रीं वरदायै नमः। या देवी सर्वभूतेषु महागौरीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्वेते वृषे समारूढा श्वेतांबरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। अथ ध्यानम् वन्दे वाञ्छितकामार्थे चन्द्रार्धकृतशेखरां सिंहारूढा चतुर्भुजा महागौरी यशस्विनीं पूर्णेन्दुनिभां गौरी सोमचक्रस्थिताम् अष्टमं महागौरी त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां
महागौरीं भजे पट्टाम्बरपरिधानां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरो किङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनं कमनीयां लावण्यां मृणालां चन्दनगन्धलिप्ताम् अथ स्तोत्रम् सर्वसङ्कटहन्त्री त्वं हि धनम् ऐश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरी प्रणमाम्यहम् सुखशान्तिदात्री धनं धान्यप्रदायिनीं डमरुवाद्यप्रियाद्या महागौरी प्रणमाम्यहम् त्रैलोक्यमङ्गलत्वं हि तापत्रयहारिणीं वददं चैतन्यमयी महागौरी प्रणमाम्यहम् अथ महागौरी कवचम् ओंकारः पातु शीर्षो मां ह्रीं बीजं मां हृदयो क्लीं बीजं सदा पातु नभो ग्रहो न पादयो ललाटं कर्णो हुं बीजं पातु महागौरी मां नेत्रं घ्राणो कपोत चिबुको फट पातु स्वाहा मां सर्ववदनो इति श्री महागौरी कवचम् सम्पूर्णम्। श्री भगवती महागौर्यै नमः।